इति नामाङ्कितस्य अस्मिन् सिंहेळार्कुल भक्तमहाजनानां सर्वेषां सककुटुम्बानां क्षेम धैर्य आयुरारोग्यदा सिद्ध्यर्थम् धन उपकारीणां धान्योपकारीणां शरीरोपकारीणां कैङ्कर्यपदानां नक्षत्रे कन्या रासौ जातायाः राजन्नामधेयस्य धर्मपत्न्यां सुमङ्गलिं महेश्वरीणाम्याः श्रवण नक्षत्रे भररासौ जातस्य परिपूर्णः आवयोः निर्मलस्य भक्तजनानां सर्वेषाम् आस्तिकजनानां सककुटुम्बानां क्षेमधैर्य धैर्य वीर्य विजय सौभर्य अभयायुः आरोग्य आरोग्य जनगात्रदा सिद्ध्यर्थं धन कनक वस्तु वाहनाभिवृद्ध्यर्थं सदा लक्ष्मी कटाक्ष प्राप्त्यर्थं सुमङ्गलीनां माङ्गल्य फलप्रसादेन च दीर्घ सुमङ्गली प्राप्त्यर्थं पुत्रपौत्र बहुपुत्र आसन्द्र